मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च विजश्च कृतश्च सुवश्च मोर्थाच व्यष्णियस्यान्यायनस्यान्यश्च भुवनश्चाधिपतिश्च स्वाहा आदित्यात्मने श्रीरुद्राय इमानि नमः पूर्णाहुति मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु जुहोदिवसोर्मेधाराधरिदिवा एषा हूयते कृतस्य वा एन मेषा धारामुष्मिल्लोके पिन्वमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यन्ते जोवसोर्धारा तेजसैवास्मै तेजोवरुन्धे अधो कामा वै वसोर्धारा कामानेवावरुन्धे ओम देवस्य गृहे गृहे देवस्य देवस्य गृहे गृहे मुनयो मुनयो गृहे गृहे मुनयः मुनयो वसन्ति वसन्ति मुनयो मुनयो वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां कवयः कवयो देवानां देवानां कवयः कवयः पार्थिवासः पार्थिवासः कवयः कवयः पार्थिवासः पार्थिवास इति पार्थिवासः देवा इदमिदं देवा देवा इदो इदं मे मे इदमिदं मे मे सुमनस्य मानो मे मे सुमनस्य मानो दिवि दिवि सुमनस्य मानो दिवि दिवि देवा देवा दिवि दिवि देवाः देवा वसवो वसवो देवा देवा वसवः वसवो दीर्घं दीर्घं वसवो वसवो दीर्घं दीर्घमायुरायुर्दीर्घं दीर्घमायुः आयुरित्यायुः अग्निर्वसुचिर्भव आदित्याय वतेजो भव विष्णुर्वश्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव धान्यं धनं वसुं बहुपुत्रलाभको शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यजमानस्य संकल्पितकार्यदिग्विजयोस्तु तथास्तु समस्त प्रजानेकानां मननद्वारा राष्ट्रपालनयोग्यता सिद्धिरस्तु सर्वे आंध्रराष्ट्र प्रजानेक मन्नन सिद्धिरस्तु सर्वे कर्षकानाम् आदर्शाभिवृद्धिरस्तु सत्याः सन्तु यजमानस्य कामाः